पुरोपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरो ततस्य त्वैष्यः बद्भ्यागुं शूद्रो अजायतः चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुहादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आस्वेदन्धरिक्षं शेष्णौध्यौ समवर्धताः पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाकुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवन्नं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मय रुजं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन्नस्त्वैवं ब्राह्मणो विद्यातस्य देवा असन्वशे प्रीष्यते लक्ष्मी च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषानाः ॐ शान्ति शान्ति शान्तिः ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् ॐ साईश्वराय